प्रथमगोपिकापदेन गोपपत्नी, द्वितीयगोपिका नाम आच्छादिका। तत्र प्रश्नः उपेन्द्रवज्रादिशयः कथं स्यात् इति। तं वारणं रणमूर्ध्नि ब्रह्मचारी गृहस्थ वानप्रस्थ संन्यास इति एवं क्रमः वर्तते। कृष्णस्य विपरीतवृत्तिः अस्ति। कथम् इत्युक्ते कारागृहं संन्यस्तवान्, गृहं संन्यस्तवान्। मधुप इव समोदं चुम्बनाप्तप्रमोदम्। अतः सः आबाल्यादेव वसनानि सङ्ग्रहीतुं सः प्रावर्तत। आयतपत्रनेत्रः कृष्णः आयत। पर्वतः महीधरः पर्वतः। वसन्तमत्यन्तसुगन्धवासितं सद्धर्म्यम् इत्यत्र हर्म्यम्। रणमूर्ध्नि वारणं मूर्ध्नि गृहीत्वा अवतारं कृतवानेव रात्रिचरान् किमर्थं रात्रावजने। वक्रत्वमहं याचे। सानुगः स्वकीयसहितः सानुगः पर्वतस्य सानुः तस्मिन् गः सानुगः सन्। विशिष्य आत्माश्रमविषये मम महती प्रीतिः अनेनापि। यो नमः हरिः ओम्। सर्वेभ्यः नमस्काराः। विदुषां चरणनलिनयोः साष्टाङ्गपादं प्रणिपत्य भगवतः अनुग्रहेण यथामति कृष्णविषयकानि पद्यानि प्रस्तौमि। विशारदान्तश्रुततत्त्वशारदीदधिद्रवाषाढविशेषलोलितं कथासुधास्निग्धसमुन्दिताशयं श्रमप्रमोषं नवनीतदैवतम्। अत्र आषाढमास आख्यमन्थानेन, आषाढ एव दण्डः, तादृशमन्थानेन श्रावणमासे मथिते सति समुत्पन्नं कृष्णाख्यनवनीतम् अस्माकं श्रमस्तोमापहारि भूयादिति प्रार्थना। तत्र विशारद अन्तःश्रुतम्, अन्तःश्रुत इति शब्दः श्रावणश्रुतं श्रावणं तत्सम्बन्धः अस्ति इति आनीतं। विशारदानाम् अन्तःश्रुतं यदवधृतं तत्त्वं तत्त्वमेव चन्द्रिका शारदी धवलं दधि, तद्दधीव शारदी दधि। तस्य द्रवः नाम तक्रं। तस्य आषाढविशेषलोलितं कथासुधास्निग्धसमुन्दिताशयं नवनीतं जले संस्थाप्यते। इदं नवनीतं कथासुधास्निग्धसमुन्दिताशयं क्लिन्नमस्ति। तद् नवनीतदैवतं नवनीतदैवतं कृष्णः इति एकपक्षः। वस्तुतः नवनीत एव दैवतं, कृष्णाख्यनवनीतमिति अभीष्टमासीत्। ततः नवनीतदैवतम् अस्माकं श्रमप्रमोषं कुर्यात् इति। चाञ्चल्यप्लुततल्लयातिमधुरस्वानप्रसन्नाम्बुदे वातप्रेरितचन्द्रिका परिणतोल्लास्यालसे पादपे सलीलतालतरले शैले च काले क्षणे कारागारकरालरङ्गशयने जज्ञे जगत्सूत्रभृत्। जगन्नाटकसूत्रधारी कृष्णः जातः इति वचनं। तत्र नाट्याचार्यः इति चेत् नाट्यरङ्गमञ्चे एव कारागारकरालरङ्गमञ्चे सः जातः। तदा सङ्गीतकम् अपेक्षते, एवं नाट्यार्थं पादकटकाः इत्यादिकं सर्वम् अपेक्षन्ते। तदर्थं मेघगर्जनमेव मन्दगर्जनमेव सङ्गीतायते। तत्र कथं नाम सङ्गीते गमकम् इति यदुच्यते तद् चाञ्चल्यगतिरेव गमकमिति कथ्यते। अत्र चञ्चला इत्युक्ते विद्युत्, तस्य भावः चाञ्चल्यम्। एवञ्च चाञ्चल्यप्लुतः मेघः, मेघे चाञ्चल्यं जायते। एवं सङ्गीतेपि चाञ्चल्यप्लुत लयः वर्तते सङ्गीते। तल्लयाति मधुरस्वान प्रसन्नाम्बुदे तादृशे सति एवं वातप्रेरित चन्द्रिका परिणतोल्लास्यालसे पादपे, पादपाः चञ्चलाः नृत्यन्ति इति। मेघासक्ति सलीलतालतरले, तालं किं तालः कः नाम मेघः यदा शैलासन्नः भवति, इदानीं सम्मिगे बरोदु इति यद्वदन्ति, तालं नाम एवं स्थाप्यते। एवं मेघानां पर्वतेषु आसक्तिः, मेघासक्तिरेव
सदृशः अस्ति। मेघासक्ति सलीलतालतरले शैले च कालेक्षणे। कालेक्षणं नाम कृष्णेक्षणं रात्रिरूप अङ्गना पश्यन्ती अस्ति कालेक्षणे। कारागारकरालरङ्गशयने जज्ञे जगन्नाटकः जगत्सूत्रभृत् इत्यादिकं कर्तुं शक्यते। मेघेषु नीरांशतया रजन्याम् अपाङ्गसङ्गूहितकज्जलेन गोपीषु वक्षश्रितचूचुकेन तदीयकार्ष्ण्यं प्रविभक्तमासीत्। कार्ष्ण्यमेव सर्वत्र आसीत्। मेघेषु नीररूपेण एवं रजन्याम् अपाङ्गसङ्गूहितकज्जलेन गोपीषु वक्षश्रितचूचुकेन सर्वत्रापि कार्ष्ण्यमेव एवं प्रस्फुरितमासीत् इति। सपूतना जीवितसूत्रसन्धिं वियोज्य दैत्यान्तरमाबबन्ध तृणेन विश्वग्जनविप्लवन्तं महान्तकावर्तविधावधत्त। पूतना जीवितमपहृत्य तृणावर्तस्यापि जीवितमपाहरत् इति। पूतना जीविताख्य सूत्रसन्धिं सूत्रग्रन्थिं वियोज्य तेनैव दैत्यान्तरं तृणावर्तरूपं दैत्यान्तरम् आवबन्ध। केन? तृणेन। अयमपि क्षुद्रः इति कृत्वा क्षुद्रेण तृणेनैव तमपि बबन्ध। कुतः इत्युक्ते विश्वग्जनविप्लवः सः विश्वग्जनानां विप्लवः जायते स्म इति कृत्वा तं बबन्ध। बन्धयित्वा महान्तकावर्तविधावधत्त। तृणावर्तः अन्तकावर्ते एव तं संस्थापितवान् इति। सजन्ममात्राद्वनमाविवेश नवं विधातुं वसुधानुभावं तथा हि लोके नवतावतारः समेतरापादितकान्तिसारात्। सः जननमात्रमेव वनमाविवेश। कुतः इत्युक्ते वसुधानुभावं नवं विधातुं वनमाविवेश। अनेन किं ज्ञायते नाम यत्किमपि नूतनं नवीनत्वं यदि वक्तव्यं नाम विद्यमानमेव उल्टं पल्टा कृत्वा स्थापयामः चेत् किञ्चित् सम्यक् भवति इति। एवं वनस्य वैपरीत्यमेव नवं विधातुं वनमाविवेश तदेव सम्यक् आसीत् इति। समेतरापादितकान्तिसारात् विषमापि कान्तिः शोभते इति। क्रतुप्रतीपं शिशुशासनेन कृतात् परस्मै शतमन्युरास प्रहारवज्रप्रतिवर्जितश्रीरूपेन्द्रवज्रातिशयः कथं स्यात्। क्रतुप्रतीपात् शिशुशासनेन कृतात् क्रतुप्रतीपात् हेतोः परस्मै जनाय अथवा भगवते कृष्णाय शतमन्युरास। सः क्रुद्धः आसीत्। इन्द्रः क्रुद्धः आसीत्। सः पुनः कीदृशः इत्युक्ते प्रतिवर्जितश्रीः। प्रहारेण सर्वानपि सन्तर्जयामास। तत्र प्रश्नः उपेन्द्रवज्रातिशयः कथं स्यादिति। अत्र उपेन्द्रः वामनरूपस्य भगवतः वज्रप्रहारः किमपि न भवति इति एकः आशयः। इतोपेकम् इदं वृत्तम् उपेन्द्रवज्रावृत्तम् इति यत् कथ्यते तत्र वज्रं सर्वदापि इन्द्रस्यैव भवति। इन्द्रायुधमेव वज्रं चेत् उपेन्द्रस्य वज्रं कथं भवति। उपेन्द्रवज्रा इति वृत्तमेव न भवति। तत् कथम् उपेन्द्रवज्रातिशयः कथं भवति। इन्द्रवज्रा युज्यते, उपेन्द्रवज्रा इत्येतत् कथं वा जाघटीति इति। उपेन्द्रवज्रातिशयः कथं भवति। पविप्रभापेलवसानुपर्वतो बभौ गलश्लिष्टबिलेशयोपमः पुरैव गोवर्धननाममण्डनं तथा न गोवर्धनमानदण्डकम्। इन्द्रः क्रुद्धः, सः ववर्ष। पविप्रभापेलवसानुपर्वतः। पविप्रभां तन्नाम वज्रायुधं वज्रप्रहारं जहार। तेन पर्वतः प्रभया पेलवसानुपर्वतः शिखरं सर्वमपि मृदु अभवत्, शिथिलितम् अभवत्। गलश्लिष्टबिलेशयोपमः। गलश्लिष्टबिलेशयोपमः चन्द्रशेखरः, रुद्रः। गलश्लिष्टबिलेशयोपमः बभौ। एवं
पर्वतः इत्यत्र सानुपर्वतः, पर्वतः महीधरः, पर्वतः पर्वशः इति पर्वतः सः बभौ, पर्वतः बभौ इति पूर्वाणि अस्य सन्ति। पर्वतः तसिल् प्रत्ययान्तशब्दः एवं भूधरः। पुरैव गोवर्धन नाम मण्डनं, गोवर्धन इति नाम्ना भूषितः पर्वतः आसीत्। भगवान् किं कृतवान्? गोवर्धनमानदण्डकं कृतवान्। तन्नाम सर्वाः अपि गोष्ठनिषण्णाः सर्वापि गावः तत्र महीधरमुपाश्रिताः इति कृत्वा गोवर्धनमानदण्डकं नाम एव मान अभवत्। नाम व्यतिरेके एव मानं भवति। अत्र गोवर्धनस्य मानं मितिः कियदासीत् नाम सर्वासां गवामपि आश्रयदातृत्वेन मानमभवत्। तत् मानदण्ड इव पर्वतः स्थितः आसीत् इति तथा भगवान् कृतवान् इति। निर्वेशपीयूषविशेषवेषं तञ्चक्रवर्त्यासनसान्द्रबन्धं रत्नाकराकृष्टविशिष्टकान्तिं समास्थदस्थाविरभावदेवः। कृष्णः कंसं जघान इति। कंसशब्दस्य कंसोस्त्री पानभाजनम् इत्युक्तरीत्या पानभाजनं भङ्क्तवान् इति। तन्नाम ह्रस्वबालाः पानीयभाजनं यथा क्षिपन्ति तथा कंसमपि अयं बभञ्ज भगवान् इति। अस्थाविरभावदेवः बभञ्ज इति। कीदृशः इत्युक्ते निर्वेशपीयूषविशेषवेषं, भोगासक्तवेषं तं चक्रवर्त्यासनसान्द्रबन्धं। कंसः चक्रवर्त्यासनसान्द्रबन्धः अस्ति, बद्धः अस्ति। एवं पात्रमपि चक्रवर्ती नाम चक्रवद्वर्तन्ते आसनं, तन्नाम आसनपीठं चक्रवद्वर्तते तत् पानीयभाजनस्य। सान्द्रबन्धं रत्नाकराकृष्टविशिष्टकान्तिम्, अतिशयकान्तियुक्तं पात्रम्। अयं तु रत्नाकरो जलनिधिः, ततः आकृष्टविशिष्टकान्तिः, तन्नाम बलात्कारेण सर्वस्यापि विप्लवं जनितवान् अस्ति। अतः तं समास्थत्, अस्थाविरभावदेवः समास्थत् इत्येतावत् उक्त्वा विरमामि। श्रीकृष्णार्पणमस्तु। कृष्णस्य लीला यस्मिन् तत् इति अर्थे कृष्णलीलम् इति। कृष्णस्य बाललीला समग्रा रचिता वर्तते, किन्तु तत्र चितान् श्लोकान् एव अद्य पठामि। आदौ मञ्चमधिविभ्राशमाणाः आचार्यवर्याः एवमेव रामकृष्णपेजत्तायवर्याश्च सादरं तोष्टूयन्ते। नमस्सभायै सभापतिभ्यश्च। आकाशवाण्या स्वमनः कृपाण्या संसद्यमानः परिनष्टमानः स्वभावसौम्यौ सहजा स्वभावौ चकारकारागृहगौ सकंसः। अतः एव कंसस्य कारागृहनिवेशादारभ्य प्रारभ्यते इदं। स्वमनः कृपाण्या आकाशवाण्या संसद्यमानः निषीदति सः, परिनष्टमानः स्वभावसौम्यौ स्वसहजा स्वभावौ, भावः भगिनीपतिः, स्वभावसौम्यौ सहजा स्वभावौ कारागृहवासिनौ चकार इति। चकार कारागृहवासिनौ। कारागतौ तावपि निर्विकारौ एकप्रकारौ मनसानुरक्तौ सुतानसोष्टामपि नालभिष्टां तोषातिरेकं व्यतिरिक्तदिष्टौ। कारागतौ तौ तथा चेदपि निर्विकारौ आस्तां। कथं? मनसा एकप्रकारो आस्तां, सर्वदा एकविषयकमनस्संसर्गवन्तौ आस्ताम्, अनुरक्तौ च आस्ताम्। एवं सुतान् असोष्टां, सप्तसुतान् असोष्टां, तथापि तौ नालभिष्टां। किं? तोषातिरेकं नालभिष्टां, यतोहि तौ व्यतिरिक्तदिष्टौ स्तः। तेषां तयोर्दिष्टं सम्यक् नासीत्, दिष्टं सम्यक् नासीत्, विधिलिखितं सम्यक् नासीत् इति। अंसेन कंसस्तनयान हिंसत् स्वभागिनेयानपि दुर्भगः सः हरिस्वसानागकुलाधिराजं सारोहिणी रोहिणमाशुतेने। तान् सुतान् कंसः अंसेन अहिंसत् नाम मारितवान्। कीदृशान्? स्वभागिनेयानपि मारितवान्। अपि च तदा किमभवत् इत्युक्ते हरिस्वसा दुर्गा नागकुलाधिराजं शेषराजं अनन्तं रोहिणीम् आशुतेने, नाम रोहिण्यां सः यथा रोहते तथा प्ररोहते, तथा रोहिणीम् आशु सा योगमाया तेने इति।
अथ गर्भं समाधत्तारिष्टतातिर्नृपप्रिया अमृतं लोकजीवातुमिन्द्रात् कादम्बिनी यथा. इन्द्रदेवात् कादम्बिनी मेघमाला अमृतं स्वगर्भे स्थापयति. एवमेव देवकी अपि अमृतं सकल अमृतायमानं देवकी स्वगर्भे लोकजीवातुं स्थापितवती इति अस्मिन् श्लोके. निस्यन्दमाने गोविन्दे स्वमनोरथसारथौ ब्रह्मादयः समाजग्मुरथोत्कीर्णाः कणा इव. यतिजवेन रथः प्रवर्तते चेत् निस्यन्दमानश्चेत् वर्तते चेत् तत्र तत् पृष्ठतः कणाः एवं प्रत्युद्यान्ति. तथैव निस्यन्दमाने गोविन्दे गोविन्दः भूमागन्तुं निस्यन्दमानः अस्ति. कीदृशः गोविन्दः? स्वमनोरथसारथौ नाम ब्रह्मादयः इति अग्रे अस्ति. अतः ब्रह्मादीनां मनोरथस्य अयं सारथिः इति. मनोरथः नाम तत्र रथः इति स्वीकृत्य तस्य सारथि नाम मनोरथनियन्ता. तादृशमनोरथसारथौ निष्यन्दमाने सति तत्पृष्ठतः रथोत्कीर्णाः कणा इव ब्रह्मादयः सर्वेपि स्तोतुम् आगतवन्तः इति कल्पना. अभिष्टूयार्भकं गर्भ ऊचुस्ते दम्पती प्रति कुलवित्तमिमं वित्तं गोप्तारन्तारकं हरिं. तं गर्भे अर्भकम् अभिष्टूय ब्रह्मादयः दम्पती प्रति ऊचुः. किम् ऊचुः इत्युक्ते हे देवकी अथवा हे वसुदेव इमं हरिं कुलवित्तं वित्तम् इति. कुलवित्तं नाम धनम् इति, वित्तं नाम वेद्धिवित्तम् इति. तथापि गोप्तारं तारकम् इत्यत्र तारं तारकम् इति यमकः अपि श्रूयते. गोप्तारं तारकं वित्तम् इति. अथायताब्जायतपत्रनेत्रः कृष्णः समस्तायुधशोभिगात्रः भूभारहाराय किमागतोऽत्र हाराभिगूढोन्नतकम्बुकण्ठः. अथ कृष्णस्य प्रादुर्भावः अत्र वर्ण्यते. आयतपत्रनेत्रः कृष्णः आयत इति. अत्र आयत नाम अयगतौ इत्यस्मात् धातोः लङ्लकारे आयत इति भवति. तादृशः आयतपत्रनेत्रः अस्ति, विशालपत्रनेत्रः अस्ति. अपि च तस्य स्वरूपं कथमासीत्? समस्तायुधशोभिगात्रः आसीत्. अपि च हाराभिगूढोन्नतकम्बुकण्ठः आसीत्. सः हाराभिगूढः नाम हारेण परिश्वक्तकम्बुकण्ठः कुतः आसीत् इत्युक्ते भूभारहरणाय हाराय सः स्वयमेव हारं धृत्वा आगतवान् इव हारं धृत्वा सः प्रादुरासीदिति कल्पना. अथायताब्जायतपत्रनेत्रः कृष्णः समस्तायुधशोभिगात्रः. अग्रे वसुदेवो वहन् कृष्णं हरेराज्ञामिवा परं रजन्यां गोकुलं गत्वा न्यास्यदग्रजनिं हरिं. कृष्णं हरेराज्ञामिव, हरिः आज्ञापितवान् वसुदेवम्. एवं च वसुदेवः हरेराज्ञामपि धरति, हरेराज्ञामिव कृष्णमपि अपरं धरति इति. नाम कृष्णः हरेराज्ञायाः नवस्वरूपः इव अस्ति इति कल्पना. तादृशं वहन् रजन्याम् अग्रजनिम् इत्यत्रापि रजनी इति शब्दः श्रूयते. अग्रजनिं रजन्यां गोकुलं गत्वा स्थापितवान्. नाम अग्रजनिः कृष्ण एव, यतोहि दुर्गापेक्षया अयम् अग्रजनिः इति. अग्रे तत्र कथा लिखिता वर्तते, तान् न पठामि. अग्रे कंसः यदा मारयितुकामः दुर्गां तत्र सन्निवेशमादाय सहोदरीं हरेर्मायां दरीसुप्तामिवोरगाम् आचिकृक्षितवान् कंसो वाग्विषं विससर्जसा. सहोदरीं दरीसुप्ताम् उरगामिव, नाम उरगः इत्यस्ति किन्तु सर्पपत्नी उरगा भवति इति हेतोः उरगामिव सहोदरीं, दरीम् इत्यत्र दरीसुप्तामिव उरगां तूष्णीम् आसीत् दुर्गा, किन्तु सः आचिकृक्षितवान्, तस्य आकृष्टुम् इष्टवान् सः कंसः. सा तु वाग्वर्जं विससर्जस् इति उच्यते. अग्रे वाग्वज्रं न वाग्विषं विससर्ज उरगत्वात्. किं विससर्ज इति न वदामि, तद् ज्ञायते इति. पुरतः पुरतो यासीद् गोपिका वेशगोपिका पूतना नूतना चीर्णचीरमण्डनमण्डिता. अग्रे बाललीला प्रारभ्यते. पुरतः नाम मधुरा पुरतः, अग्रे पुरतः पुरतो यासीत् गोपिका वेशगोपिका इति. गोपिका वेशे
गोपिकावेशेन गोपिका, प्रथमगोपिकापदेन गोपपत्नी, द्वितीयगोपिका नाम आच्छादिका इति। गोपिका पूतना कीदृशी? नूतनाचीर्णचीरमण्डनमण्डिता, सा पुरतः आयासीदिति। तया पूतनया दत्तं तनयापासनाय सः उरसो रसमास्वाद्य तस्यासूनपि बत्समं। तया पूतनया दत्तं, पूतनया इत्यत्र तनया इति श्रूयते, अतः तनयापासनाय सः, सर्वतनयानाम् अपासनाय निबर्हणाय दत्तम् उरसः रसम् आस्वाद्य तत्समम् असूनपि अपिबत् इति। कण्ठोपकण्ठसन्नद्ध कृष्णपिष्टतनुस्तदा विहाय शस्त्रणावर्तोपतत्प्राणान् विहाय सः। कण्ठोपकण्ठं तृणावर्तः कण्ठोपकण्ठे, तस्य कण्ठस्य उपकण्ठे समीपे सन्नद्धः कृष्णः आसीत्। तेन कृष्णेन पिष्टतनुः सन् विहाय सः नाम आकाशात् असून् विहाय सः अपतत् इति श्लेषः। अनामयं तारितदेवयोनेर्विचारयन्त्यामिदमाह गोप्याम् अनामयं वृक्षयुगं तमित्थं कृष्णस्य पायात् कलभासितं नः। इयं कल्पना मया प्रायः बहुत्र कृता वर्तते, अत्रापि सङ्गच्छते इति अत्र एवम्। अनामयं किं प्रसङ्गः कः इत्युक्ते, यमलार्जुनौ पातितवान् अस्ति कृष्णः उलूखलेन साकं। तत्र भीता सती यशोदा पृच्छति, तारितदेवयोनेः कृष्णस्य, देवयोनिः नलार्जुनौ नलकूबरमणिग्रीवौ, तादृशस्य कृष्णस्य अनामयम् आरोग्यं विचारयन्त्यां जनन्याम् अयमिदमाह। किमित्युक्ते, त्वम् अनामयम् इति पृच्छसि खलु, सत्यमहं वृक्षान् अनामयम् इत्येव मम उत्तरम् इति। एवं रीत्या कलभाषितं तस्य कृष्णस्य पायादिति। नागोपयो गोपयस्त्वं नापयो जठरे मम इति दष्टारुणोष्ठो स भभञ्ज क्षीरभाजनम्। अत्र यद्यपि विपरिणामः अस्ति, इदं पूर्वमागन्तव्यमासीत्, किन्तु अत्र कृष्णं यदा लालयन्ती आसीत् यशोदा, मध्ये क्षीरम् उदगमत्। तस्मिन् मनः, क्षीरे मनः यशोदायाः आसीत् इति अस्य कोपः अभवत्। तत्र कोपस्य प्रकारम् अत्र वर्णयामि। कृष्णः कथयति, अगोपयः नाम मां न अगोपयः, मां न भाषितवती त्वं, किन्तु गोपयः अपि नापयः नाम क्षीरमपि न दत्तवती, अतः मम कोपः अस्ति इति हेतोः सः क्षीरभाजनं भभञ्ज इति अस्मिन् श्लोके। बलरामबलाघात सम्पातितखराग्रणीः बभूव तस्मिन् विपिने श्रीकृष्णस्तालकुञ्चिका। अत्र तालवनस्य प्रसङ्गः। बलरामस्य बलाघातेन सम्पातितखराग्रणीः रासभश्रेष्ठमारकः कृष्णः, नाम कृष्णः न मारितवान्, बलभद्रेण मारयितवान्। अतः सः कृष्णः कीदृशः आसीत् इत्युक्ते, तालकुञ्चिका इति, नाम तालस्य लाक् इत्यस्य कुञ्चिका वर्तते। एवं तालफलस्य अयं कुञ्चिका, नाम तालसम्पादने अयं कुञ्चिकारूपेण आसीत् इति कल्पना। अहिंसान् हिंस्यमानं तम् अहिंसविषदारुणं फणाङ्गहारदलितगरलं सरलं व्यधात्। अहिंसानपि, हिंसारहितानपि जनान् हिंस्यमानम् अहिंसः नाम अहिंसः कृष्णः कीदृशं विषदारुणं किमकरोत् इत्युक्ते, फणाङ्गहारदलितगरलम् अकरोत्। फणासु अङ्गहारेण तस्य गरलं दलितमभवत्, अतः तादृशदलितगरलं सः सरलं चकार, नाम कष्टेन न दलितगरलं चकार, किन्तु सरलं चकार इति। अग्रे सानुगः सानुगो भूत्वोच्चाटयन्दानवान्नवान् गोवर्धनोच्चाटनेन धेनून कृतमोदितान्। सानुगः स्वकीयसहितः, सानुगः पर्वतस्य सानुः, तस्मिन् गः सानुगः सन् उच्चाटयन् दानवान् नवान्, तत्र नवनवाः दानवाः उत्पद्यन्ते स्म, तान् सर्वानपि नवान् दानवान् उच्चाटयन्। उच्चाटनम् इत्यत्र उच्च अटनम् इत्यपि पदच्छेदः भवति, अतः गोवर्धनस्य उच्चे अटनेन धेनून् मोदितान् कृता इति। उच्चाटनं द्विधा अपि तस्य उपपन्नम् इति अन्तिमश्लोकः। लयजलदतनुत्रं जीवनस्थेमवेत्रं लयजलवटपत्रं हस्तसन्न्यस्तगोत्रम्
अमरवरपवित्रं चित्तवृत्तं पवित्रं दिशति शमतिमात्रं गोपिकाकण्ठसूत्रम्. अत्र गोवर्धनोद्धरणप्रसङ्गः. अयं सर्वाकारेण सर्वान् रक्षति इति. कथम् इत्युक्ते जलदस्य प्रलयजलदस्य अयं तनुत्रः कवचमिव वर्तते इति. एवं जीवनस्थेमवेत्रं, जीवनस्थेम्ने वृद्धाः काष्ठं धरन्ति. एवम् अयमपि तत्र स्थेमार्थं सः वेत्रवतिव स्थितवान् अस्ति इति. नाम वेत्रमिव न वेत्रमेव अयम् इति कल्पना. लयजलवटपत्रं, वटपत्रं प्रलयजलेपि वर्तते, कृष्णः तस्मिन्नेव स्वपिति. अतः लयजलस्य अयं वटपत्रयो वर्तते. नाम तत्र लयजले यथा न निमग्नाः स्युः तथा अयं रक्षति इति. हस्तसन्न्यस्तगोत्रं, हस्ते तस्य गोत्रं पर्वतः अस्ति. अमरवरपवित्रम्, अत्र पवित्रं नाम पविः, तस्मात् त्रायते इति पवित्रः. अमरवरस्य इन्द्रस्य पविः नाम साक्षात् वज्रायुधं न, किन्तु थण्डर् बोल्ट् अपि नाम शम्पा अपि तत्र वज्रायुधम् इत्येव हेतोः पवित्रं कृष्णः. अपि च चित्तवृत्तं पवित्रं, पवित्रं नाम पूतम् इति. तादृश गोपिकाकण्ठसूत्रं, कण्ठसूत्रं कण्ठमाश्लिषति. एवं गोपिकानाम् अयं कण्ठसूत्रमेव वर्तते इति गोपिकाश्लेषकः इति ज्ञायते. तादृशं अतिमात्रं शं दिशति अस्माकम् इति. अन्तरात्मातिमन्दात्मा सूये त्वत्स्तुतिपल्लवम् अनसूयेऽर्पितं भूयो भयापायेर्भकाकृतौ. अहम् अन्तरात्मा अतिमन्दात्मा, त्वत्स्तुतिपल्लवं, त्वत्स्तुत्याख्यपल्लवम् असूये, नाम असूये नाम स्तुतवान्, नाम यथा वृक्षः सूते फलम्, अहमपि असूये. तादृशं फलं पल्लवम् अनसूये त्वयि अर्पितं भवेदिति अर्पयामि. कथम् इत्युक्ते भूयो भयापाये, भूयो भयस्य अपायः कृष्णः, तादृशे अर्भकाकृतौ त्वयि अर्पितम् इदं भवेदिति. यद्यपि अत्र गुणाः केऽपि न सन्ति चेदपि एतावत्पर्यन्तं श्रुत्वा अनुगृहीतवद्भ्यः सर्वेभ्यो अपि धन्यवादान् समर्पयामि. श्रीगुरुभ्यो नमः. हरिः ओम्. नमः सभायै. त्रादौ संक्षेपतः कंसवधम् उद्दिश्य 5 श्लोकाः विरचिताः. तत्पूर्वम् एकं श्लोकं प्रस्तौमि. रजनीजनदृल्लक्ष्य शङ्काटङ्कितमानसः लीनत्वं स्वात्मनः कर्तुं नीलत्वं किं प्रपेदिवान् इति. कृष्णः नीलः किमर्थमस्ति इत्युक्तौ रजनीजनदृल्लक्ष्य शङ्काटङ्कितमानसः. रात्रौ कारागृहतः वृन्दावनं गच्छति चेत् तत्काले केन वा मम दर्शनं भवति वा इति शङ्काटङ्कितमानसः सन् अयं तादृशरात्रौ लीनः भवेयम् इति चिन्तयित्वा तद् रात्रिवर्णः एव नीलः अभवत् इति. अग्रे कंसवधं संक्षेपतः किञ्चित् प्रस्तौमि. यात्रा परिक्लान्तसवाजिसूतं प्रस्थाप्य निर्यात् पुरमब्जनाभः स्वदर्शनस्तब्धशरीरचेष्टैः रुद्धप्रमोदैर्नृपदण्डभीत्या. अक्रूरः तत्र रथेन आनीतवान्. अनन्तरं रात्रापरिक्लान्तसवाजिसूतम् अक्रूरं प्रस्थाप्य पुरं निर्यात् अब्जनाभः स्वदर्शनस्तब्धशरीरचेष्टैः तत्र पुरजनैः वीक्ष्यमाणः. पुनः ते कथं सन्ति नाम रुद्धप्रमोदाः, नृपदण्डभीत्या कंसभीत्या ते रुद्धप्रमोदाः सन्ति. तादृशरुद्धप्रमोदैः जनैः समीक्ष्यमाणः सबलः सबालः ससारसंसारसुसाररूपः स्वलङ्कृताङ्गः कृतराजवेषाः समर्चितश्चन्दनलिप्तदीप्तिः. अयं कृष्णः सर्वैः जनैः समीक्ष्यमानः, सबलः सः बालः, संसारसुसाररूपः ससार. अनन्तरं कृतराजवेषः नाम तत्र रजकस्य अन्तिके राजवस्त्रं सर्वं गृहीत्वा तं इति तत् सर्वं कथा. समर्चितश्चन्दनलिप्तदीप्तिः, चन्दनमपि तत्र त्रिवक्रया गृहीतम् इति संक्षेपतः कथाम् आनीय अग्रे. अथ प्रविश्य स्वपुरीमपूर्वामपूरयत्कार्मुकमप्रमेयः परैरधार्यां परिवारशोभि बभञ्ज चैतत् किल पर्पटीं वा.
तत्र पुरीं प्रविश्य अपूर्वां पूर्वम् अनेन न प्रविष्टं तादृशपुरीं प्रविश्य कार्मुकं अपूरयत्। अनन्तरं तद् बभञ्ज इति। कथं बभञ्ज न पर्पटीमिव सुलभतः बभञ्ज इति। अनन्तरं सवारणं वारणमूर्ध्नि मूर्ध्नि प्रगृह्य गर्ह्यक्रियमक्रियं च विधाय रेजे रजनीशभासाः कंसान्तरोत्पादितभीपदोऽयम्। अनन्तरं तत्र द्वारस्य अग्रे स्थितं वारणं रणमूर्ध्नि वारणं मूर्ध्नि गृहीत्वा प्रगृह्य गर्ह्यक्रियः गजः गर्ह्यक्रियः अस्ति। तादृशगर्ह्यक्रियं वारणं प्रगृह्य तम् अक्रियं व्यधात्, नाम तं मारयामास इति। विधाय रेजे रजनीशभासाः कंसान्तरोत्पादितभीपदोऽयं। कंसस्य अन्तरं मनः, तस्मिन् भीजनकपदः अयमस्ति। सः अन्तः प्रविशन्नस्ति इति कारणतः तस्य कंसस्य भयम् इतोपि प्रवर्धमानमस्ति। तादृशपदः अयम् अन्तः प्रविवेश इति। अग्रे ततः समासाद्य समल्लवल्लभान् अलाभमात्रान् प्रविधाय जैत्रः पदाभिघाता हितहृद्विघातः मञ्चं समुत्प्लुत्य उदग्रतोऽभूत्। समल्लवल्लभान्, सः कृष्णः मल्लवल्लभान् मल्लयुद्धविशारदान् तत्र चाणूरमृष्टिकादीन् समासाद्य तान् अलाभमात्रान् प्रविधाय, तेषां लाभः किमपि न जातः कृष्णस्य आगमनेन। तादृश अलाभमात्रान् प्रविधाय जैत्रस्सन् हृद्विघातः, कंसस्य हृद्विघातः अस्य पदाभिघातेन भवति। सः कंसमुद्दिश्य प्रवर्तमानः अस्ति, अतः एकैकपदाभिघातेन अपि तस्य हृद्विघातः एव भवति। तादृशपदाभिघाताहितहृद्विघातः मञ्चम् उद्दिश्य समुत्प्लुत्य उदग्रतो भूत्, कंसस्य उदग्रतः अभूत् इति। अनन्तरं कृष्णाब्जविस्फूर्जितसानुमण्डलः आलोकसंवर्तितचित्तवृत्तिः नास्ति कृष्णाब्जविस्फूर्जितसानुमण्डलस्तद्घट्टनभ्रष्टसमस्तकीर्तिः आलोकसंवर्तितचित्तवृत्तिः विपक्षकक्षः क्षयमापतूर्णम्। अयं कृष्णः मेघः इव वर्तते। तादृशमेघः, कृष्णाख्यमेघः कंसाख्यपर्वतं विस्फूर्जितवान्, तत्र आगत्य आघट्टितवान्। तद्घट्टनभ्रष्टसमस्तकीर्तिः सः अभवत्। मेघस्य घट्टनेन तत्रस्थ चलनं, नाम पर्वतस्य या वेषः अस्ति सः भग्नः, नाम कंसः भग्नः। अनन्तरं मेघः पर्वतम् आवृणोति चेत् पर्वतः न दृश्यते, तथा कंसः मञ्चं, कृष्णः मञ्चम् उद्दिश्य आगतवान् अस्ति, अतः कंसः इदानीं न दृश्यमानः अस्ति। मेघः यथा पर्वतम् आवृणोति तथा इदानीं कृष्णः एव कंसम् आवृतवान् अस्ति। तादृश आलोकसंवर्तितचित्तवृत्तिः विपक्षकक्षः सः कंसः, कंसाख्यपर्वतः। पर्वतः विपक्षः वर्तते, पक्षरहितः वर्तते। कंसः अपि कृष्णस्य विपक्षः इति विपक्षकक्षः। तादृशशुष्कतृणम् इव सः क्षयमाप, कंसः क्षयमाप इत्युक्त्वा मम वाग्व्यापारं विरमामि। श्रीकृष्णार्पणम्। श्रीगुरुभ्यो नमः। हरिः ओम्। अधिमञ्चं विराजमानाः आचार्यवर्याः सादरं प्रणम्यन्ते। नमस्सभायै सभापतिभ्यश्च। सन्न्यस्य गेहं वनमाविवेश नीलाकरः सन् गृहमाविशत्सः गुरुवसन्नापसमस्तविद्यां व्यत्यस्तवृत्तिः खलु देवलीला। यथा सर्वेषां नराणां ब्रह्मचारी गृहस्थ वानप्रस्थ सन्न्यास इति एवं क्रमः वर्तते। कृष्णस्य विपरीतवृत्तिः अस्ति। कथम् इत्युक्ते कारागृहं सन्न्यस्तवान्, गृहं सन्न्यस्तवान्, ततः वनमाविवेश, वृन्दावनम् आविवेश, ततः नीलाकरः सन्, नाम नीलामुवाह। तदनन्तरं सान्दीपिगुरु समस्तविद्याम् आप। एतादृशव्यत्यस्तवृत्तिः एव भगवतः लीला इति अस्य श्लोकस्य अभिप्रायः। प्रभाकरेणास्तसमस्तकान्तिं
निशाश्रयं रुद्रकपर्दकुन्दम् उत्तेजयन् चन्द्रमिवातिरात्रे बभूव नीलोऽपि जितार्कराशिः। सः कृष्णः रात्रौ जातः। किमर्थम् इत्युक्ते प्रभाकरेणाश्च समस्तकान्तिं, नाम प्रभाकरः चन्द्रस्य कान्तिं सर्वं गृह्णाति, अतः सः निशाश्रयः अस्ति। अनाश्रयत्वात् केवलं निशाश्रयः अस्ति। कीदृशः तस्य योग्यता का इत्युक्ते रुद्रकपर्दकुन्दः अस्ति, नाम रुद्रस्य शिरसि उपविष्टः। कुन्दः इत्युक्ते कुन्दपुष्पं, तत्र रुद्रकपर्दवासी तं वासिनं चन्द्रम् उत्तेजयन्, नाम उत्तेजयन् नाम सपोर्ट् कुर्वन्, तथा अतिरात्रे नीलः अपि जित अर्कराशिः, जित सूर्यसमूहः सः आविर्बभूव इति। तस्मिन् प्रजातेऽखिलसज्जनानां कंसाज्ञया सन्नतकुट्मलास्याः बभूवुरामोदविहस्ततुण्डाः कृष्णे स कृष्णाभ्रलये भगेव। संरक्षणार्थं भुवनत्रयाणाम् आदौ जनेच्छावगमो हि हेतुः राज्यं विसृज्यादिपदं स लोके सन्न्यस्तवाञ्जात इति प्रतर्कः। सः कृष्णः जातः सन्नेव राज्यं सन्न्यस्तवान्, नाम मथुराराज्यं तस्मात् बहिर्गतः। किमर्थम् इत्युक्ते सर्वेषां भुवनानां संरक्षणार्थं प्रथमं ज्ञातव्यं के कुत्र सन्ति, तेषां सुखदुःखादीनां ज्ञानम् आवश्यकमिति कृत्वा सः राज्यं त्यक्त्वा वनं गतः, लोके गतः इति। मासेन वे गर्भ इवातिपूर्णैः घनैः सघट्टैरसमुद्गिरद्भिः मार्गे फणैः सेवितमात्मनृत्ये कथं नु पादैः प्रहरस्य शेषम्। सः वसुदेवः यदा तं कृष्णं गोकुलं प्रति नयति तदा शेषः छत्रीभूतः सन् कृष्णं शिशेव। तादृशं सर्पं त्वं तव नृत्ये, नाम ताण्डवे पादेन अधरीकरोषि इति कल्पना। कृष्णे विवृद्धे व्रजगोपिकाकरप्रघर्षसञ्जातसुधांशुकल्पः पक्षद्वितीये वहि लोकदृष्ट्या क्षयं क्रमेणापसमस्तसारम्। कृष्णे गोकुले वर्धमाने सति सकलमपि नवनीतं नाशं बभूव। कथम् इत्युक्ते यथा पक्षद्वितीये नाम कृष्णपक्षे चन्द्रः यथा क्रमेण क्षयं प्राप्नोति, तथैव कृष्णे विवृद्धे समस्तसारं समस्तनवनीतमपि क्षयम् आप इति उक्तम् अवाग्यापरात् विरमामि। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। आसनमधिभासमानाः कविवर्याः सादरं प्रणम्यन्ते। नमः सभायै सभापतिभ्यश्च। अद्य अहं कृष्णस्य विषये कांश्चन श्लोकान् प्रवच्मि। हरिस्सदेवक्युदरान्निशीथे शशीवसप्रादुरभोद्धरित्र्यां दिगष्टके रात्रिचराञ्जिहीर्षोर्गुणोचिता भाति विभावरी सा। कृष्णः देवक्युदरान् रात्रौ भूमा वजने। किमर्थं रात्रौ वजने? महान् खलु प्रातःकाले जातव्यम् इत्याकाङ्क्षायां कृष्णः अवतारं कृतवानेव रात्रिचरान् हन्तुं, तदर्थं रात्रावजने इति। सहस्रनेत्रोऽपि घनान्दिदेश मुकुन्दलीलानवलोकनेन अलक्षितानन्तगुणानुभूतेः किमक्षिलक्ष्यस्य विभाति कृत्यम्। गोवर्धनोद्धरणप्रसङ्गे इन्द्रः जातरोषः सन् सहस्रनेत्रोऽपि इन्द्रः कृष्णस्य लीलामजानन् ववर्ष। तथा हि अलक्षितानन्तगुणानुभूतेः इन्द्रस्य अक्षिलक्षमपि लक्षाक्षिवानपि कृत्यं न अगमत् इति। प्रसूनकोशैर्घनवर्षपाति निपातिभिर्भासित सर्वगात्रः
गोविन्दहस्ताम्बुजसङ्गसौख्यप्रहृष्टरोमोद्गमाबभासे यदा वर्षाः अपतन् तदा गोवर्धनपर्वतेन विद्राविताः अभूवन्। तत् कथं भाति इत्युक्ते श्रीकृष्णस्य हस्तसङ्गेन रोमाञ्चनवान् सन् पुष्पाणि विद्रावितान्यभूवन् इति। भुजङ्गनाथोत हि देवसेवितं गोविन्दपादाम्बुजमाददंश कथं नु चक्षुश्रवसो मुकुन्दचरित्रचित्रश्रुतिगोचरं स्यात्। यदा कालिङ्गमर्दनं कृष्णः अकरोत् तदा कालीयसर्पः कृष्णस्य पादौ उपससर्प। तत् किमर्थम् उपससर्प? कृष्णः महान् खलु इत्युक्ते श्रवणोज्झितत्वात् सः कृष्णस्य मुकुन्दचरित्रचित्रश्रुतिगोचरं कथं स्यात् चक्षुश्रवसः न भवति इति। विषैर्वृतं नागपतिं स कृष्णः पादेन शिक्षन्नपि तत्कृताङ्कैः तार्क्ष्याद्भयं तस्य जहार देवो क्रोधोऽपि देवस्य वरेण तुल्यः। कृष्णः क्रुद्धोऽपि कालियम् अमर्द। तस्य मर्दनेन स्वपादचिह्नितेन गरुडः तं न गरुडाद्भयं न वर्तते। तस्मात् देवस्य कृष्णस्य क्रोधोऽपि वरेण तुल्यः एव इत्युक्त्वा मम वाग्व्यापारात् विरमामि। श्रीकृष्णार्पणमस्तु। वन्दे मुकुन्दमानन्दप्रदम् इन्दीवरोदरं पद्महस्तं पद्मनाभं पद्मिनीवल्लभं भजे इति श्रीकृष्णार्पणम्। श्रीगुरुभ्यो नमः। हरिः ओं। नमः सभायै, मित्रवर्याय रामकृष्ण पिजत्तायवर्याय भूयांसि नमांसि। कृष्णाष्टमी पर्वणि किञ्चिदिव कृष्णस्तुतिः विहिता वर्तते। तत्र ऋतुसंहारम् आधारीकृत्य किञ्चिदिव अत्र प्रयतितमस्ति। तदत्र पठामि। निदाघप्रावृड्हिमशीतशैशिरं वसन्तमत्यन्तसुगन्धवासितं सर्वर्तुशोभाञ्चितपूर्णषड्गुणं नमामि गोपीसुतमादिपूरुषम्। षड्ऋतूपेतं श्रीकृष्णं नमामि इत्युक्त्वा मङ्गलाचरणरूपं पद्यमिदं। तदनन्तरं वसन्तः कथं भवति इत्युक्ते अशोकताम्राधरपाणिपल्लवशोकगोपी वनिता विनोदः। अशोकताम्राधरपाणिपल्लवशोकगोपी वनिता विनोदः लसन्समायूरसुपिच्छमौलिः वसन्तगोपालकबालमौलिः। सः वसन्तगोपालकबालमौलिः। वसन्तः इति तत्र ऋतुः। निदाघः कथं वर्तते? सतप्तवातागमदीपितस्मरः सवल्लकी काकलिगीतनिस्वनः सचन्दनाम्बूत्कलितातपक्लमो निदागरूपोऽनुमताङ्गनागणः। निदागरूपः अत्यन्त तापितवातागमेन दीपितस्मरः सवल्लकी काकलिगीतनिस्वनः अत्र मधुरध्वनियुक्तः सचन्दनाम्बूत्कलितातपक्लमः। निदागरूपः यद्यपि दोषाः भान्ति परं ते दोषाः अत्र शमिताः निवारिताः। निदाघरूपः अयम् अनुमताङ्गनागणः। वर्षर्तुवर्णनं सुज्ञानतो याक्तसुभक्तमानसः प्ररूढभक्त्यङ्कुरश्रीनिकेतनः। तत्र वर्षासु अङ्कुरिताः भवन्ति सर्वाणि सस्यानि। अतः सुज्ञानतो याक्तसुभक्तमानसप्ररूढभक्त्यङ्कुरश्रीनिकेतनः तटित्प्रभोद्दीपितपुण्यकीर्तनो वर्षर्तुलीलोल्लसतीह माधवः। शरद्वर्णनं
व्यत्यस्तवृत्तं विकचकुसुमरम्यं गोपिकामञ्जुलास्यं मधुप इव समोदं चुम्बनाप्तप्रमोदं विरचयति स पुत्रो गोपिकाया निशासु शरदिव कृतगात्रः श्रीनिवासो मलासु। गोपिकायाः मुखविकासकः हास्यविकासकः भवति शरत्कालः कृष्णः च मधुप इव समोदं चुम्बनाप्तप्रमोदं सर्वेभ्यो तादृशसमोदं चुम्बनाप्तप्रमोदं विरचयति गोपिकामञ्जुलास्यं विरचयति स पुत्रो गोपिकाया निशासु शरदिव कृतगात्रः शरत्कालः इव श्रीनिवासो मलासु। हेमन्तः तुहिनकिरणशुभ्रः शुक्लशीतांशुगर्भः शीतांशुगर्भत्वं च स्वस्य चन्द्रवंशे उत्पन्नत्वं शुक्लशीतांशुगर्भः दितिकुलकृतशिक्षः गोत्रभिद्गोत्ररक्षः इति। तत्र दितिकुलकृतशिक्षः शरत् हेमन्तकाले तत्र दुष्टानां कष्टकालः इति अत्यन्तशीतकालः दुष्टानां च कष्टकालः इति भाव्यते। एवञ्च दितिकुलकृतशिक्षः गोत्रभिद्गोत्ररक्षः गोत्रभिदा तत्सकाशात् गोत्ररक्षः इति। कविजनकृतमोदः कामिनी बन्धुरेशः निजजनपरितापं हन्ति हेमन्तरूपः। शिशिरः अत्र शिशिरः इति किमर्थमुच्यते इत्युक्ते तत्र नाशकः अयं तत्र सौन्दर्यनाशकः इति कृत्वा शिशिरः इति। शशति कुजनदुष्टस्थाणुशोभाविशेषः शशति कुजनदुष्टस्थाणुशोभाविशेषः हृदयति शिशिरेऽस्मिन् शीर्णपर्णावसादः भुवि सुजनकुलानां पुण्यसंरक्षितानां स्वमथितसुमानां पद्मिनीनां विकासः। यद्यपि अयं अशोभाकालः अस्ति परेषां स्थाणुरूपाणां परं तत्रापि सज्जनानां सुजनानां उदयकालः एव अस्ति। शिशिरेण शैत्येनैव खलु तत्र पद्मिनीनां विकासः अपि भवति इति एवम् इदं शिशिरस्य वर्णनम्। अन्ते समारोपरूपेण अन्तिमं पद्यं ऋतुगणगुणगानं कृष्णभावेन कीर्णं कविहृदयविनोदं भूयसे भूयतान्मे न च कुकविनिन्दा सम्पतेत् शीर्ष्णिकर्तुः शरणजनरिरक्षा दीक्षरामैकभर्तुः इति। अत्र रामैकभर्तुः इत्यस्य रामः एकः भर्ता इत्युक्ते रामः इत्युक्ते भर्तृत्वं च इन्द्रत्वं तथा च राघवेन्द्रः इति। रामैकभर्तुः राघवेन्द्रस्य मम शिरसि कुकविनिन्दा मापतेत् इति प्रार्थयित्वा विरमामि। श्रीकृष्णार्पणमस्तु। श्रीगुरुभ्यो नमः। कृष्णं वन्दे मन्थपाशधरं दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं भैष्मीमध्वकरार्चितम्। अस्य आत्माश्रमस्य आचार्यान् मम गुरुकल्पान् तत्र भवतः राघवेन्द्रवर्यान् सप्रश्रयं प्रणिपत्य अत्रत्याः सर्वे अपि छात्राः वस्तुतः चिरात् परिचिताः, तस्मात् तेषां मुखं द्रष्टुं तेषाञ्च काव्यानि श्रोतुं ममापि महान् उत्साहः सर्वदापि। तस्मात् आत्माश्रमं प्रति आगमनं नाम ममापि मनः उत्कायते सर्वदापि। तस्मात् एतादृशं न आश्रमम् अश्रमेण इत्यस्ति खलु, तस्मात् अश्रमेणैव आश्रमं प्राप्तः। विशिष्यं श्रमापनोदोपि अनेन काव्यश्रवणेन भवति, तस्मात् हेतोः महते प्रमोदाय। विशिष्य आत्माश्रमविषये मम महती प्रीतिः अनेनापि हेतुना, यत् प्रायेण गुरुकुलेषु यत् शास्त्रसपर्या सम्यगेव प्रवर्तते, न तु काव्यविषये तावत् किञ्चिदिव सर्वात्मना इति न वदामि, परन्तु किञ्चिदिव तत्र अनास्था इति वक्तुं शक्यते। तद्विषये अत्र प्रायेण सर्वोऽपि छात्रः काव्यविषयेपि प्रवृत्तिः तत्र ग्रहणदृष्ट्या पुनश्च
सर्जनदृष्ट्या उभयत्रापि उभाभ्यामपि दृष्टिभ्यां प्रवृत्तिः अत्र छात्राणाम् इष्यते आचार्यैः, पुनश्च सर्वेपि अत्रत्याः प्रेर्यन्ते इति महते मोदाय। यत् शास्त्राणि अस्माकं बुद्धिसम्पत्तिं जनयन्ति, काव्यञ्च भावसम्पत्तिं। जीवने तावत् बुद्धिः भावश्च उभावपि अत्यन्तम् आवश्यकौ। तस्मात् हेतोः भावसम्पत्तिः अस्माकं काव्यग्रहणेन काव्यास्वादनेन सम्पद्यते। तेन साकं यदा वयं किमपि नूतनं कल्पयामः इति यदा चिन्तयामः तदानीम् इतोप्यधिका भावसम्पत्तिः भावपुष्टिः भवति। तस्मात् हेतोः काव्यास्वादः अवश्यं कर्तव्यः। आस्वादस्तु द्वेधापि, तत्र भावयित्री प्रतिभा कारयित्री प्रतिभा उभे अपि प्रतिभे वस्तुतः पुष्टे भवेताम्। अयमेको अंशः। द्वितीयः, साहित्यसंस्कारः अस्माकं वाणीं प्रसादयति। तत्र कश्चित् वाकोपि वर्तते, यो योजयति साहित्ये तस्य वाणी प्रसीदति इत्यपि वर्तते। पुनश्च अयं जगन्नाथपण्डितो ब्रूते, व्यासतु सतु गौतमतु व्यालेन्द्रतु यो न वेत्ति साहित्यं तं प्रति सम्प्रति कं प्रति शिरोमदीयं पुरश्च नतिरश्च इति स ब्रूते। व्यासतु सतु गौतमतु, व्यास इव आचरतु व्यासतु, गौतमतु व्यालेन्द्रतु। एवञ्च व्यासः वेदान्तशास्त्रं, गौतमः न्यायशास्त्रं, व्यालेन्द्रः व्याकरणम्। एवञ्च एतानि शास्त्राणि कियन्ति वा अधीतानि भवन्तु, यो न वेत्ति साहित्यं, यस्साहित्यं न वेत्ति तं प्रति मम शिरः तत् पुरश्च न तिरश्च। तस्मात् यदा सः साहित्ये कृतसंस्कारः भवति तदानीमेव अहं तम् आद्रिये इति तादृशः भावः। यतः साहित्यं तादृशं संस्कारम् अस्माकं मनसः वाचश्च विदधाति इति तत्र भावः। तया धिया अत्र प्रत्यहं या सपर्या प्रवर्तते सा च अत्यन्तं मोदाय। एतावदुक्त्वा पुनश्च अद्य यत् यश्च काव्यपाठः अत्रत्यैः छात्रैः प्रस्तुतः अत्यन्तं मोदाय अकल्पत। विशिष्य आचार्याणां कल्पना एव अत्यन्तं हृद्या वर्तते। यत् सर्वेष्वपि ऋतुषु कृष्णभावः यः वीक्ष्यते स च भगवतः श्रीकृष्णस्य विभूतिः अस्माभिः तत्र विभूतियोगाध्याये अक्षराणामकारोऽस्मि द्वन्द्वस्साम ऋतूनां कुसुमाकरः इत्युक्तमस्ति। परन्तु आचार्याः तत् विस्तार्य सर्वेषु ऋतुषु कृष्णस्य भावं यत् पश्यन्ति तत् हृद्यं, यत् मया भावसम्पत्तिरिति उक्तं, भगवत्तत्त्वम् अस्माभिः सर्वत्रापि यत् द्रष्टुं शक्यं तत्र अत्यन्तं मोदाय अकल्पत। एवञ्च अस्य शुभाङ्गस्य जज्ञे जगत्सूत्र धृत् इति वा भृत् इति वा, जगत्सूत्रभृत् तत्। एवञ्च सर्वेषामपि प्रायेण श्लेषपाटवम् अत्यन्तं सुष्ठु वर्तते, स्पृहणीयं वर्तते। तथा च तस्य पद्येषु दृष्टं। तथा च अन्तरात्मनः आकाशवाण्या स्वमनः कृपाण्या इति कृपाणी शब्दः मम अत्यन्तं हृद्यः। तत्रापि तत् रक्षणार्थं तस्मिन्नर्थे कृपाणी इति स्त्रीलिङ्गशब्दः। तथा च तत्र इदमपि प्रासोऽपि यः आनीतः अत्यन्तं हृद्यः। एवम् अन्यत्रापि अनामयम् इति श्लेषस्तु तस्य सानुगः इति श्लेषः। एतत् सर्वम् अत्यन्तम् अरोचिष्ट। अभिरामस्य पद्येषु तत्र व्यत्यस्तवृत्तिः अत्यन्तं हृद्या अभवत्। आश्रमक्रमः, कृष्णस्य तावत् विलोमः इति। काव्यं नाम तथा लोके यत् सहजं तद्विरुद्धं यदा अस्माभिः विचित्रभावधर्मांश तत्त्वप्रख्या च दर्शनम् इति। तस्मात् तया धिया तत् अत्यन्तं मोदाय कल्पत। एवञ्च संरक्षणार्थं भुवन इति किमपि श्रावितं, तदपि तत्र हेतुत्प्रेक्ष्य अरोचिष्ट। एवं सुधर्मकाव्ये तावत् रात्रिचरान् हन्तुं रात्रौ वजने इति तत्र हेतुः अपि अत्यन्तं हृद्यतया न्यवेशि। सहस्रनेत्रोऽपि इति विशेषणानां साभिप्रायेण निवेशनं तत् परिकरालङ्कारः इति कथ्यते। साभिप्राये विशेष्ये तु परिकराङ्कुरः इति। वस्तुतः वृथा विशेषणं काव्येषु न प्रयोज्यं।
तथा च साभिप्रायैः विशेषणैरेव काव्यमत्यन्तं फुल्लति। तत्र अन्ये चमत्काराः न सन्ति चेदपि विशेषणं यदा साभिप्रायं भवति तदानीं तस्य गजवत् गाम्भीर्यम् आगच्छति। तत् अहं विशेषेण परिकरालङ्कारम् अत्यन्तं स्पृहयामि, यतः गाम्भीर्यं किञ्चित् आतनोति तस्मात् हेतोः। तादृश्यः कल्पनाः अत्र दृष्टाः। एवम् अनन्तस्यापि तत्र वारणशब्दे तेन चमत्कारः कश्चित् आसादितः। एते सर्वेपि अत्यन्तं मोदाय अकल्पन्त इत्युक्त्वा अहं मामिकां स्तुतिं प्रस्तुतिं च करवै। आदौ विषयकानि कतिपयानि पद्यानि श्रावयामि। एतानि विभिन्नेषु प्रसङ्गेषु प्रायेण कृतानि अवधानप्रसङ्गेषु। वन्दे विनूत्नजलदं हरिनामधेयं वर्षन्तमिष्टमखिलं भजकव्रजस्य किन्त्वस्ति चित्रमिह भक्तशिखाभृतो यत् स्त्रीपुंसभेदमपहाय नटन्ति सर्वे। कृष्णः विनूत्नजलदः, कृष्णं जलदरूपेण वयं बहुत्र पश्यामः। अयञ्च भजकव्रजस्य इष्टं वर्षति। किन्तु अस्ति चित्रमिह यत् भक्ताः मयूराः मयूरेषु प्रायेण पुमान् मयूरः नटति इति प्रसिद्धिः। किञ्च कृष्णरूपं मेघं दृष्ट्वा भक्तरूपाः मयूराः स्त्रीपुंसभेदमपहाय सर्वेपि नृत्यन्ति इति इदं कृतं। कृष्णः बाल्ये तावत् तत्र गोपीनां वसनानि अचूचुरत्। तत्र किञ्चित् कारणम् एवम् उत्प्रेक्षितम्। अधिसभमनुजाया मानगुप्त्यै भविष्यत्यविरलवसनानि प्रारभै सङ्ग्रहीतुम् इति हरिरबलानां वल्गुवासांस्य अहार्षीत् हृदयमनुपमानां दुर्गमं वेधसोऽपि। अधिसभं भविष्यति अनुजायाः मानगुप्त्यै मया तत्र वसनानि आवश्यकानि। यत् उत्तरत्र भाविनि काले तत्र द्रौपद्याः मानहानिर्भविष्यति, तस्याः मानगुप्त्यै वसनानि आवश्यकानि। अतः सः आबाल्यादेव वसनानि सङ्ग्रहीतुं सः प्रावर्तत इति। अनुपमानां हृदयं वेधसोऽपि दुर्गमं, तेषां तावत् दूरदृष्टिः तावती भवति यत् ब्रह्मा अपि ज्ञातुं न समर्थो भवति इति। सततं समेत्य वरधेनुभिः समं सुरधेनु दिव्यचरिताभिरन्वहं नवनीतसारहृदयो भवद्धरिर्मृदुलन्ततो निभृतमस्य मानसं। कृष्णस्य हृदयम् अत्यन्तं मृदु स्निग्धमिति वयं कथयामः। कथम् इति तत्र इदं चिन्त्यते। सुरधेनु दिव्यचरिताभिः वरधेनुभिः, तत्र सः सन्ततं धेनुभिः साकमेव उवास। ताश्च धेनवः सुरधेनुवत् अत्यन्तं पवित्राः। तस्मात् अस्य हृदयमपि नवनीतसारं सम्पन्नं, सः तावन्मार्दवं सः प्राप इति। पुनश्च अपरं किञ्चित् कृष्णस्य लघु पादयुग्मं, किञ्चित् नीलं पादयुग्मं किञ्चित् चित्रमासीत्। तत् चित्रं विलोक्य इदं पद्यं विलिखितं। मृदुलमिदं लघुतममपि पदकमलं गोपतेस्तथापि सुधीन्द्राः अवलम्ब्यैतदविरतं भववारिनिधिं तरन्ति तत्किल चित्रम्। इदं मृदुलं लघुतममपि, तत्र ग्रहीतुं पर्याप्तं स्थानमपि न वर्तते, अत्यन्तं मृदुलमपि। तथापि सुधीन्द्राः एतदविरतम् अवलम्ब्य भववारिनिधिं तरन्ति। यत् समुद्रे महद्भिस्तरङ्गैः अत्यन्तं कष्टभूते समुद्रे अस्माभिः कथञ्चित् तरणार्थं दृढं महत् किमपि आलम्बनम् आवश्यकं। किञ्च भववारिनिधेः तरणार्थम् एतत् लघुतमं मृदुलं कृष्णस्य पादयुग्मम् एतेषां साहाय्यं करोति, तत् किल चित्रम् इति।
नान्यत् किमपि याचेहन्तान्निधेहि मदुक्तिषु कुब्जातनुस्थितां पूर्वं वक्रतां यामपाहरः। अहं कविः सन् अहं याचे, किं याचामि इति चेत् वक्रत्वम् अहं याचे। तत् तस्य प्रदाने भवतः कष्टं किमपि नास्ति, कुतश्चित् तत् सङ्गृह्य आनेतव्यमिति नास्ति। पूर्वं कुब्जायाः तनौ यत् वक्रत्वं तत् क्षिप्तं खलु, यत् तत् वेस्ट् भवतः दृष्ट्या तावत् तत् क्षिप्तमासीत् खलु, तदेव मम वाक्षु तत् निधेहि, तावदेव अहं याचे, न ततोप्यधिकम् इति। एवं एवञ्च वक्रत्वं तनौ तावत् न शोभते, परन्तु वाचि शोभते इति इदमपि। इदं सद्यः एव स्वातन्त्र्योत्सवः सम्पन्नः इति कृत्वा तत्सन्दर्भे स्वातन्त्र्योत्सवविषये स्वातन्त्र्यविषये किञ्चन पद्यम् अथवा प्रायेण उपत्रिंशानि पद्यानि वर्तन्ते। काचित् कविता पूर्वं 10 वर्षेभ्यः प्राग् विलिखिता। अयं प्रसङ्गः अस्ति इति कृत्वा ततः कतिपयानि पद्यानि श्रावयित्वा अहं विरमामि। तत्र मङ्गलपद्यं भगवद्ध्यानविषयकं। प्रतिकलं जगतः प्रतिवेविशन्नयति यो निजनाम समर्थतां, दिशतु मे प्रतिभामतिवाहयन् रसमयान् समयान् समयान्वहम् इति। भगवान् जगतः प्रतिकलं प्रतिवेविशन् निजनाम समर्थतान् नयति। विष्णुरिति नाम तावत् सः व्याप्नोति, प्रतिवेवेष्टि इति भवति। एवञ्च सर्वत्रापि व्याप्नुवन् सः नाम इदं करोति। स च रसमयान् समयान् स मया सह मया सह इति पुनः मा लक्ष्मीः। एवञ्च लक्ष्म्या सह रसमयान् समयान् अतिवाहयन् सः मे प्रतिभां दिशतु इति इदं कृतम्। अत्र अयं कश्चन वृत्तान्तः परिकल्पितः, यत् स्वातन्त्र्योत्सवदिवसे अहं कश्चन बालः स्वातन्त्र्योत्सवं समाचर्य ततः प्रत्यागच्छन् काञ्चित् अद्राक्षं, सा च भारतधारिणी, तया साकं कश्चन संवादः प्रवृत्तः इति किञ्चित् इतिवृत्तं कल्पितम्। धृत्वा चारुतरत्रिवर्णवसनं कृत्वा ध्वजोल्लासनं गीत्वा मञ्जुलराष्ट्रगीतमपि च ध्यात्वा च धीरोत्तमान्, स्वातन्त्र्यप्रतिलब्धिसम्मदमहापूराप्लुतात्मा मुहुर्दर्शं दर्शमपूर्वमुत्सवविधिं यामि स्म गेहं स्वकम्। एतत् उत्सवस्य कर्तव्यानि धृत्वा चारुतरत्रिवर्णवसनं ध्वजोल्लासनं कृत्वा मञ्जुलराष्ट्रगीतं गीत्वा धीरोत्तमान् ध्यात्वा स्वातन्त्र्यप्रतिलब्धिसम्मदमहापूराप्लुतात्मा मुहुः दर्शम् उत्सवविधिम् अहं गृहं यामि स्म। मार्गे काचन द्युतियुता दृष्टा प्रभावोज्ज्वलाप्याक्लान्ता सदुपघ्नवृक्षविरहाद्वल्लीव मल्लीमयी वल्ली इव सा प्रभावोज्ज्वलापि आक्लान्ता भूमौ पतिता। कथं सदु उपघ्नवृक्षविरहात् यथा वल्ली निपतति तद्वत् सा पतिता आसीत्। मेघास्फालितचन्द्रिकेव विहता शेषप्रभा चक्षणात् तामेतां परिसान्त्वयन् मृदुतमां प्रासारयं भारतीं, तां परिसान्त्वयन् मृदुतमां भारतीं प्रासारयम्। अयि विराजसि भाग्यमिवक्षितेः वपुरपीदमतीतवसुन्धरं, किमु तथापि शुचं व्रजसीदृशीं सुवदने वदनेह भवेद्भयम्। क्षितेः भाग्यमिव विराजसि त्वं, तथा च इदं वपुः अतीतवसुन्धरं लोकातिगं वपुः, किमु तथापि शुचं व्रजसि हे सुवदने वद नेह भयं भवेत्। अत्र भयं मासु, वदने इति तत्र यमकं कृतम्। एतन्निशम्य वचनं मुखमुन्नमय्य संवृत्तमारभत विश्वसिता प्रवक्तुं, सम्प्रत्ययं क्वनु मनो व्रजति क्वनेति निश्चेतुमम्बुजभवोऽपि भवेन्न शक्तः। सा झटिति समाश्वस्य सा वक्तुम् आरभत।
सम्प्रत्ययं मनः सम्प्रत्ययं क्व व्रजति क्व न व्रजति इति निश्चेतुं भगवान् अपि असमर्थः। तन्नाम केषुचित् वयं प्रत्ययं प्राप्नुमः, केषुचित् प्रत्ययं न प्राप्नुमः। तत्र परिचयो वा चिरपरिचयो वा न कारणं, कश्चन अन्तःस्पन्दः एव तत्र हेतुः इति भावः। सा किमपि वक्तुम् आरभत इति। सम्पन्नातिनुतैः सुतैरपि पराधीनाद्यया संस्थिता रूपेण त्रिदिवेश योषिदतिगाप्याप्ता परीभावितां साहं भारतधारणीति वदनाद्यावद्गिरो नोद्गताः तावद्बाष्पनिरुद्धकण्ठविषया सा लुप्तसत्त्वापतत्। अहं अतिनुतैः सुतैः सम्पन्नापि पराधीना अद्यापि स्थिता अस्मि। अहं भारतधारिणी इति सा यावत् गिरः नोद्गताः तावत् बाष्पनिरुद्धकण्ठविषया सा लुप्तसत्त्वा अपतत्। सञ्चारितामुपगतैः सममेव दुःखस्तम्भप्रमोहभयविस्मयमुख्यभावैः एष क्षणं विकलितो धृतिमेत्यपश्चात् प्रश्नानवर्षमतिवेलसमुत्कचेताः। सपदि दुःखस्तंभ प्रमोह भय विस्मय मुख्य भावाः सममेव सञ्चारितामुपगताः मयि। एते भावाः प्रश्नान् अवर्षम्। धृतिं धात्री भृद्भिर्वसु च वसुमत्या सुफलया शुचित्वं नित्यौघैरतनुतटिनीभिश्च दधति अजय्यं च क्षत्रं बहुभिरधिसङ्ग्राममरैः सदा जैत्रा मातः किमिति मनुषे स्वां परगतां। त्वं सदा जैत्रा, हे मातः, कथं धात्रीभृद्भिः धृतिं प्राप्ता वर्तसे त्वं। अत्रत्यैः पर्वतैः धृतिः, एवञ्च वसुमत्या भूम्या वसु, नित्यौघैः अतनुतटिनीभिः शुचित्वम्, अजय्यं क्षत्रम्, एवञ्च एतैः सम्पन्ना त्वं कथम् आत्मानं परगतां मनुषे। महितमहसा घर्षं सपत्नकुलेन तद्बलमतिबलं कर्षं क्षयं बहुवर्त्मभिः विदधुरिह सद्धर्म्यं धर्म्यं स्वतन्त्रमयं सुत न परविषया दूना भवेद्भवती कथम्। अत्र अस्मदीयाः योद्धारः महितमहसा घर्षं सपत्नकुलेन तैः महान् सङ्ग्रामः कृतः। अतिबलं तद्बलं कर्षं क्षयं, तत्र तेषां बलं यद्वर्तते तत् क्षयं नीतम्। एतावत् कृत्वा स्वतन्त्रमयं यत् धर्म्यं सद्धर्म्यं, धर्म्यं धर्मादनपेतं सद्धर्म्यम् इत्यत्र हर्म्यं, सत् विदधुरिह सद्धर्म्यं धर्म्यम् इति सन्धिबलेन तत्र इदं कृतं। यत् स्वतन्त्रमयं हर्म्यं एतैः कृतं वर्तते, तस्मात् त्वं न परविषया दूना त्वं परविषयात् न परविषयात् दूना भवेद्भवती कथं। भवती किमर्थं दूना तान्ता वर्तते, उपतप्ता वर्तते इति प्रश्नः। एतत् सर्वं श्रुत्वा सा वक्तुम् आरभत इति। भान्ति ममोपरिहाराः किन्तु न हि शुचो भवन्ति वरपरिहाराः। मम उपरिहाराः भान्ति ममोपरिहाराः किन्तु न हि शुचो भवन्ति वरपरिहाराः। मम शोकस्य परिहाराः इतोपि न सम्पन्नाः। रुचिरावनिरमणीयं न तु पुनरस्याश्चरित्रमतिरमणीयम्। इयं रमणी रुचिरा, परन्तु अस्याः चरित्रं न अतिरमणीयम् इति। अनुपमसुषमाक्रमणं यावदिहाभूदनिष्टमयमाक्रमणं पश्चादुपनतमोहा भूवं प्रतियाति सुसमयो नतमोह इति किञ्चित् एतदर्थं यत्नः कृतः, यमकार्थं यत्नः कृतः। तत्र सा एवं कथयति, तात्पर्यम् एवं वर्तते यत् भौतिकं स्वातन्त्र्यं प्राप्तं परन्तु बौद्धिकं स्वातन्त्र्यं न प्राप्तमस्ति इति सा विलपति इति। विलापः नाम सा आत्मनः दुःखं तत्र प्रकाशयति इति। मम उपरि हाराः भान्ति परन्तु दुःखस्य परिहाराः न प्राप्ताः। अहं शरीरेण अत्यन्तं रमणीया,
अवनिर् परन्तु चरित्रं न तु अतिरमणीयम् इति। अनुपमसुषमाक्रमणं यावदिहाभूदनिष्टमयम् आक्रमणं पश्चादुपनतमोह अहम् अभवम् उपनतः मोहः यस्याः तमोह सुसमयः न प्रतियाति उपनतमोह न तमोह इति कृतम्। आर्जवौदार्यसौशील्यमुख्यैर्मत्सूनु संस्थितैः दुर्दशामुपयातासं गुणैरपि सतां मतैः। वस्तुतः आर्जवम् औदार्यं सौशील्यम् इत्यादयः गुणाः वस्तुतः गुणाः, परन्तु असत्सु प्रयुक्ताः गुणाः दोषाय कल्पन्ते। अहं तावत् एतैः गुणैः मत्सूनु संस्थितैः दुर्दशाम् उपयाता आसं बहुकालं यावत्। औदार्यसौशील्यमुखा गुणा अपि गता अपात्रेषु भजन्ति दोषतां। दानं प्रशस्तं पयसो मनीषिभिः परन्न तत्कालभुजङ्गमानने। पयसः दानं प्रशस्तं, परन्तु कालभुजङ्गमानने तस्य दानं न प्रशस्तम् इति। मुक्ता कथञ्चिद्यवनाङ्ग्लशासनान्नाप्ता तथापीह हृदा प्रसन्नतां। मत्पुत्रबुद्धिष्वधुनापि संस्थिता मनोदुनोति प्रतिपर्वदासता इति। वेषो वाणी व्यवहृतिततिः पद्धतिः शिक्षणानाम् आचाराश्चाध्ययनविषया उत्सवारीतयश्च सर्वेप्येते परसृतिगता भारतं शब्दमात्रं स्वार्थेनो न खलु विलसेत् केवलः कोऽपि शब्दः। वेषः वाणी व्यवहारः शिक्षणपद्धतिः आचाराः अध्ययनविषयाः उत्सवाः रीतयश्च एते सर्वेपि परसृतिगताः। भारतं शब्दमात्रम् एवञ्च स्वार्थेन ऊनः कोऽपि शब्दः न विलसति। अर्थहीनशब्दः कान्तिहीनः भवति इति। एवम् इदम् उत्तरत्र कतिपयानि पद्यानि धात्रीव्याप्ता विपिनविषया व्योमयाताश्च वृक्षाः पुष्णन्ति स्म वनिमतितमां व्यायता दीर्घिकाश्च उत्सृष्टार्था भवनविसरा वाहनाल्यश्च तस्याः मुष्णन्त्यद्य श्रियमनुगतास्तैर्विशेषैः क्रमेण। पूर्वं तावत् धात्रीव्याप्ताः विपिनविषयाः भूमौ सर्वत्र वनि, व्योमयाताश्च वृक्षाः, व्यायताः दीर्घिकाश्च अवनिं पुष्णन्ति स्म। इदानीं तत्तत् स्थितिः उत्सृष्टार्थाः भवनविसराः वाहनाल्यश्च एताभिः सा स्थितिः। एवञ्च धात्रीव्याप्ताः विपिनविषयाः न इदानीम् अवकराः उत्सृष्टार्थाः। व्योमयाताः वृक्षाः न भवनविसराः। एवञ्च व्यायताः न तु दीर्घिकाः वाहनाल्यः वाहनराजिः इति। एवञ्च मुष्णन्त्यद्य श्रियमनुगताः तैर्विशेषैः क्रमेण। कथमानन्दमेष्यामि सत्येवं ब्रूहि भारत इत्युक्त्वा मामपश्यत्सा बाष्पपर्याकुलेक्षणा इत्यादिकं तत्र अन्ते तां प्रति मम प्रतिज्ञां श्रावयित्वा विरमामि। मम नाम सः यः बालः तत्र वर्तते। यावत् प्राणाधरन्ते मम वपुषि शुभे त्वत्प्रभावाभिपूताः स्थानं मानं च तावत् तव जगति धृतं संव्यवस्यामि कर्तुम्। आयास्यत्येष कालोऽप्ययि तव गुरुतां प्रार्थयन्ते नृलोकाः। कः कालो भासुरत्वे जलदहतरुचेर्भास्वतो दीप्तिराशेः। यावत् प्राणाधरन्ते मम वपुषि शुभे त्वत्प्रभावाभिपूताः, प्राणाः अपि त्वत्प्रभावेण अभिपूताः, तावत्पर्यन्तं स्थानं मानं च तव जगति धृतं कर्तुं संव्यवस्यामि। अहं व्यवस्यामि। सोऽपि कालः आगमिष्यति तव गुरुतां प्रार्थयन्ते नृलोकाः। सर्वेपि परिहारार्थं त्वन्मुखं पश्यन्ति। जलदहतरुचेः भास्वतः दीप्तिराशेः सूर्यस्य जलदहतरुचेः
तस्य मेघावृतत्वं कियन्तं कालं वा तिष्ठति कः कालः भासुरत्वे जलदहतरुचेः भास्वतो दीप्तिराशेः सूर्यश्च दीप्तिराशिः तस्य मेघाच्छन्नत्वं कञ्चिदेव कालं तिष्ठेत् न तु पूर्णं कालम् इति न तु चिरम् इति तथा उक्त्वा उपसंहारपद्यानि पश्चाद्वर्तन्ते समयस्य एतदर्थम् अहम् अधिकं न इतोपि अधिकं न गच्छामि एतावता एव अधिकः समयः गृहीतः मया तस्मात् पुनरपि तत्र भवतः सर्वानपि अहं साधुवादैः प्रतोष्य अभिनन्द्य च कृष्णाष्टम्याः अयं पर्वकालः श्रीकृष्णविषयकाणां वस्तुतः कृष्णः कवीनां विभूतिः प्रायेण कृष्णकथां यदि वयं इरेस् करिष्यामः अस्माकं भारत चरित्रात् तर्हि प्रायेण बहवः कलाप्रकाराः सीदन्ति दारिद्र्यं प्राप्स्यन्ति तत्र काव्यमिति यः प्रकारः वर्तते तस्यापि सैव स्थितिः लोकाः कृष्णः तथा किमर्थम् अकरोत् एवं किमर्थम् अकरोत् इत्यादिकं यत् पृच्छन्ति परन्तु कृष्णस्य जारचोरादिकं यत् लोके कथ्यते तन्नाम चेष्टाः याः वर्तन्ते ताश्चेष्टाः दूरीक्रियन्ते चेत् कलाः एव शुष्यन्ति वीक्षतां रामं स्वीकृत्य तत्सर्वं कर्तुं न शक्यते अन्येपि देवाः ये वर्तन्ते वैदेशिकाः देवाः अपि ये वर्तन्ते तेष्वपि एतादृश सरसत्वम् अस्माभिरानेतुं न शक्यते एवञ्च सरसः सुभगश्च देवः वर्तते कृष्णः इतोपि इतोपि 100 अथवा 1000 पद्यानि वयं रचयेम इति चेत् तत्र आकरः वर्तते तावत् सः ददाति एतावता बहवः कवयः सुबह्वेव लिखितवन्तः सन्ति कृष्णविषये तत् वयं जानीमः एव मुकुन्दमाला वा भवतु अत्र रुक्मिणीशविजयेपि तत्र श्रीकृष्णस्य बाललीलाप्रसङ्गाः अत्यन्तं चारुतया वर्णिताः एतत् लीलाशुकस्य कृष्णकर्णामृतं तु अत्यन्तम् अमृतप्रायमेव तथा कृतेष्वपि नैकेषु काव्येषु इतोपि वयं रचयितुं शक्ष्यामः इति चेत् कृष्णस्य माहात्म्यं किं वा वर्णनीयं तस्मात् पुनरपि सर्वेभ्योऽपि भगवतः श्रीकृष्णस्य अस्मिन् उत्सवे अभिनन्दनानि वितीर्य अहं विरमामि धन्यवादाः